प्रिय छात्राः, पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। आत्मीय छात्राः, राज्य शिक्षण संशोधना विभागतः विद्यागम योजनायां संवेद इति नाम्नि वयं सर्वे समुपस्थिताः। दशमी कक्षा छात्राः प्रथमभाषात्वेन संस्कृतं ये स्वीकृतवन्तः ते सर्वे अत्र समुपस्थिताः। भवतां सर्वेषाम् आत्मीय स्वागतं व्याहरामि। प्रिय छात्राः, वयं जानीमः पाठ्यपुस्तके त्रिविध विचाराः भवन्ति, यथा गद्यभागः, पद्यभागः, व्याकरणं। तत्र गद्यभागस्य कश्चन पाठः अद्य स्वीक्रियते। नाम अस्ति ज्ञानदीपः। भागद्वये पाठ्यते। अस्मिन् अवधौ प्रथमः भागः, अपरस्मिन् अवधौ द्वितीयः भागः पाठ्यते। आत्मीय छात्राः, भवन्तः सर्वे टिप्पणी पुस्तकं स्वीकृत्य लिखन्तः गच्छन्तु। यावत् शक्यं सावधानेन पाठयामि। शब्दार्थः लेखनीयः, व्याकरणांशः लेखनीयः। आहत्य पाठस्य सारः भवतां सर्वेषां टिप्पणी पुस्तके आवश्यकः भवति। अतः इदानीं सर्वे सिद्धाः इति भावयित्वा ज्ञानदीपः अयं पाठः पाठ्यते। सर्वे वयं जानीमः ज्ञानस्य प्राप्तिः कथं भवति? परिश्रमेण भवति। अध्ययनं विना ज्ञानस्य प्राप्तिः न भवति। अज्ञानस्य निवारणं यदा भवति तदा एव ज्ञानस्य प्राप्तिः। न हि ज्ञानेन सदृशम् इति वयं सर्वे श्रुतवन्तः। प्रिय छात्राः, अज्ञानं यदा निवारितं भवति तदा एव ज्ञानस्य प्राप्तिः। अध्ययनं विना ज्ञानस्य प्राप्तिः न भवति। इदानीं पश्यामः ज्ञानदीपः। संस्कृतं नाम दैवी वाक्, अन्वाख्याता महर्षिभिः। एतत् दण्डिनः वचनं। महाकवि दण्डिना एतत् प्रोक्तं। दशकुमारचरितं प्रसिद्धं काव्यं दण्डिनः वयं जानीमः। अतः देववाणी एषा संस्कृतभाषा बहुभिः ऋषिभिः बहुधा प्रस्तुता अस्ति। भारतीय ज्ञानपीठ प्रशस्तिः इदं सर्वत्र प्रसिद्धमस्ति। अस्य शब्दस्य श्रवणेन अस्माकं कर्णाटकराज्ये कन्नडभाषालोके 8 विद्वांसः ज्ञानपीठप्रशस्त्या पुरस्कृताः सन्ति, यथा कुवेम्पु, द.रा. बेन्द्रे, मास्ति इत्यादयः। एवं ज्ञानपीठप्रशस्तिः उत्तमविचारः। अस्य पुरस्कारस्य विषये नाम अस्य ज्ञानपीठप्रशस्तिपुरस्कारस्य विषये किञ्चिदिव ज्ञातुं प्रयत्नं कुर्मः। प्रतिष्ठापकौ कथम् आरब्धम्, अस्य वैशिष्ट्यं किम् इत्यादि इदानीं क्रमशः पश्यन्तः गच्छामः। भारते संस्कृतसाहित्यक्षेत्रे अपूर्वां सिद्धिम् अभिलक्ष्य प्रतिवर्षं दीयते एषा प्रशस्तिः। पश्यतु, दि टैम्स् आफ् इण्डिया पत्रिकायाः परिवारः सर्वत्र प्रसिद्धः। तत्र श्री साहु शान्ति प्रसाद जैन तथा श्रीमती रमा जैन एताभ्याम् अस्याः संस्थायाः प्रतिष्ठापनं कृतं। प्रिय छात्राः, एवम् अस्माकं संविधाने बह्व्यः भाषाः स्वीकृताः। 8मे अनुच्छेदे कासाञ्चन भाषाणां तत्र पुरस्कारः कृतः। तासु भाषासु कश्चन लेखकः सम्यक् यदि ग्रन्थं विरचयति, श्रेष्ठकृतिं सम्पादयति, तस्मै अयं पुरस्कारः दीयते। पश्यतु,
कः योग्यः भवति इत्युक्ते एषा प्रशस्तिः भारतस्य संविधानस्य 8 अनुच्छेदे याः भाषाः उल्लिखिताः तासां भाषाणाम् अत्युत्तम भारतीय लेखकस्य कृते दीयते। प्रिय छात्राः पश्यन्तु, एवमस्ति, यः साहित्यक्षेत्रे सः ग्रन्थं रचयति, सर्वप्राथम्यं भवति, सर्वत्र श्रेष्ठकृतिः इति गौरवास्पद स्थानं प्राप्नोति, तदा एषा प्रशस्तिः दीयते। तर्हि कदा आरम्भः अभवत् इति चिन्तयामः चेत् एषा प्रशस्तिः 1990 वर्षे मे मासस्य 22 दिनाङ्के अभवत्। अग्रे पश्यामः। तर्हि एषा प्रशस्तिः समग्रां सिद्धिम् अभिलक्ष्य दीयते इति पूर्वम् अवलोकितम्। पश्यन्तु छात्राः, एतावता काले 42 विद्वांसः एनां प्रशस्तिं प्राप्तवन्तः। तत्र 6उत्तर-2000 वर्षीया प्रशस्तिः संस्कृतस्य अभवत्। अत्यन्तं गौरवं जनयति, आनन्दं जनयति, अस्माकं सर्वेषां सन्तोषं जनयति। तत्र अस्ति प्रसिद्धेषु लेखकेषु अन्यतमः प्रोफेसर् सत्यव्रत शास्त्री महोदयः। एषः संस्कृतभाषालोके एनां प्रशस्तिं प्राप्तवान्। पश्यन्तु, एष एव महोदयः डॉक्टर सत्यव्रत शास्त्री महोदयः। पश्यन्तः सन्ति खलु प्रिय छात्राः, अयं सर्वत्र प्रसिद्धः डॉक्टर सत्यव्रत शास्त्री महोदयः। इदानीं तत्र पुरस्कारः अस्ति, एवं गण्यैः पुरस्कृतः महोदयः, तदपि चित्रं पश्यन्तः सन्ति, डॉक्टर सत्यव्रत शास्त्री महोदयः। इदानीं क्रमशः तस्य बाल्यम्, अध्ययनं, परिश्रमः एवं सर्वेषु विषयेषु किञ्चिदिव अंशतः परिचयं प्राप्तुं वयम् इदानीं प्रयत्नं कुर्मः। प्राचीनकवयः यथा सुरभारत्याः सेवां कृत्वा जन्मसार्थक्यं प्राप्नुवन्, तथा अर्वाचीनाः कवयः अपि एवं प्रयत्नं कृतवन्तः। व्यासभासकालिदासबाणमुख्यकविभिः इति वयं श्रुतवन्तः। कालिदासः अतीव प्राचीनकविः। एवमेव महाभारतस्य कर्ता वेदव्यासः, रामायणस्य कर्ता वाल्मीकिमहर्षिः, बाणहर्षचरितस्य कादम्बरीग्रन्थस्य रचयिता, एवं प्रसिद्धाः कवयः प्राचीनकाले यथा विराजमानाः आसन्, एवं आधुनिके काले अपि बहवः संस्कृतकवयः विद्वांसः विराजन्ते संस्कृतभाषालोके। तेषु मुकुटमणिरिव विराजते डॉक्टर सत्यव्रत शास्त्री महोदयः। प्रिय छात्राः, तर्हि अस्य जन्म कदा अभवत्, कुत्र अभवत्, इदम् इदानीं पश्यामः। 30-उत्तर-90 वर्षे लाहोर नगरे महोदयस्य जन्म जातम्। डॉक्टर सत्यव्रत शास्त्री महोदयस्य मातापितरौ प्रोफेसर चारुदेव शास्त्री, माता रामरखी। अन्यम् एकं विषयं वक्तुम् इच्छामि अस्मिन् अवसरे। सहजतया वयं चारुदेव शास्त्री अथवा सत्यव्रत शास्त्री इति दोषोच्चारणं कुर्मः, न करणीयं। दोषपरिमार्जनम् एवम् अस्ति। शास्त्रीन् शब्दः नकारान्तः, अतः चारुदेव शास्त्री इति वक्तव्यं, सत्यव्रत शास्त्री इति वक्तव्यं। नकारान्तः पुल्लिङ्गः, शास्त्रीन् शब्दः। तर्हि बाल्यं कथमासीत् इत्युक्ते मातापित्रोः प्रभावः अधिकतया जातः। प्रोफेसर चारुदेव शास्त्री महोदयः महान् वैयाकरणः आसीत्। यथा संस्कृतभाषा प्रपञ्चे पाणिनेः नाम वयं सर्वे जानीमः। अष्टाध्यायी इति श्रेष्ठ संस्कृत व्याकरण ग्रंथं दत्तवान् अस्ति लोकोपकारकः पाणिनि महर्षिः। एवमेव पिता चारुदेव शास्त्री अपि अभिनव पाणिनिः इति नाम्ना प्रख्यातः। एवमेव एषः महोदयः राष्ट्रपति प्रशस्त्या पुरस्कृतः,
एवं शिरोमणि संस्कृत साहित्य प्रशस्त्या अपि पुरस्कृतः चारुदेव शास्त्री महोदयः। पश्यतु, माता रामरखी एषापि संस्कृतभाषां सम्यक् ज्ञातवती। अतः गृहस्य परिसरः कथम् आसीत् इति चेत् सर्वदा संस्कृतमयः आसीत्। मातापि संस्कृतं जानाति, पितापि संस्कृतं जानाति। सहजतया बालकस्य उपरि एषः अतीव उत्तम परिसरः आसीत्, अतः उत्तमं प्रभावं जनितवान्। परिसरस्य कारणतः सहजतया एषः संस्कृतक्षेत्रे प्रसिद्धिं प्राप्तवान्। पश्यतु, गृहस्य परिसरः कथम् आसीत् इति चेत् संस्कृतमयः आसीत् इति दत्तमस्ति। पत्नी उषा संस्कृतविदुषी आसीत्। एवं समग्र संस्कृतपरिवारः एव शास्त्रीमहोदयस्य गृहे विराजते स्म। विद्याभ्यासः कुत्र कथम् आसीत् इति क्रमशः पश्यामः। आरम्भिकविद्याभ्यासस्तु पितुः सन्निधौ एव आरब्धः। अनन्तरम् एषः महोदयः प्रसिद्धकाशीक्षेत्रं यदस्ति विश्वनाथदेवस्य देवालयः, तत्र पुण्यक्षेत्रे महोदयस्य संस्कृताध्ययनम् अभवत्। यत्र मदनमोहन मालवीय विश्वविद्यालयः विराजते तत्रैव अयं महोदयः संस्कृतस्य अध्ययनं कृतवान्। अहो भाग्यम्! अनेके पंडिताः तत्र व्यराजन्त, तेषां सन्निधौ संस्कृतस्य अध्ययनं कृतवान्। पंजाब विश्वविद्यालय द्वारा संस्कृतेन BA पदवीं MA पदवीं च प्राप्तवान्। तदपि प्रथमश्रेणीमेव प्राप्तवान् अस्ति एषः महोदयः। अर्थात् बाल्ये एव एषः अतीव चतुरमती आसीत्, तीक्ष्णबुद्धिः आसीत्। अतः संस्कृतक्षेत्रे अतीव प्रसिद्धं नाम प्रोफेसर सत्यव्रत शास्त्री महोदयस्य। पश्यन्तु प्रिय छात्राः, एवमेव अध्ययनं कुर्वन् महोदयः PhD पदवीं प्राप्नोति। कान्सेप्ट् आफ् टैम् एंड स्पेस इन् वाक्यपदीयं, वाक्यपदीये कालदेशयोः परिकल्पना इति महाप्रबन्धस्य डॉक्टर ऑफ फिलॉसफी इति उपाधिं काशी विश्वविद्यालयतः प्राप्नोति। नाम संशोधन क्षेत्रे अपि महान् परिश्रमः अस्य महोदयस्य। प्रिय छात्राः, एवं क्रमशः एकैकं स्तरम् अतीत्य विद्वान् भवति एषः महोदयः। सहजतया सर्वत्र आदरं प्राप्नोति, गौरवं प्राप्नोति। सहजतया उद्योगप्राप्तिः सर्वत्रापि दरीदृश्यते। अग्रे एषः उद्योगं कुत्र कृतवान् इति इदानीं पश्यामः। महोदयस्य अध्ययनानन्तरं डॉक्टर सत्यव्रत शास्त्री महोदयः देहली विश्वविद्यालये प्राध्यापकः अभवत्, प्रोफेसर अभवत्। एवमेव संस्कृत विभाग प्रमुखः HOD इति वदामः, हेड ऑफ द डिपार्टमेंट, तत्र कला संख्या प्रमुखश्च भूत्वा दायित्वं निरवहत्। एवं सः संस्कृत विभागे अपि संस्कृत भाषा शिक्षणस्य प्रसारं कृतवान्, महत्वभूतं दायित्वं स्वीकृतवान्। अग्रे पश्यामः। उत्कलराज्ये पुरी जगन्नाथ विश्वविद्यालयस्य उपकुलपतिरपि आसीत्, नाम वाइस् चान्सलर् भूत्वा निवृत्तः। एवं क्रमशः हिमालय इव अस्य महोदयस्य व्यक्तित्वं वर्धमानम् आसीत्। प्रिय छात्राः, वयं जानीमः यस्य एवं परिश्रमः भवति अथवा यस्यां भाषायां संपूर्ण ज्ञानं भवति तदा सहजतया विविध पदेषु अलंकृताः भवन्ति। तत्र अन्यतमः डॉक्टर सत्यव्रत शास्त्री महोदयः। पश्यन्तु, एषः महोदयः न केवलं भारतदेशे विदेशे अपि संस्कृत भाषा शिक्षणस्य प्रचारं करोति। गेस्ट लेक्चर रूपेण विदेशं गच्छति। तत्र बैंकॉक, बेल्जियम,
थाईलैंड, जर्मनी इत्यादि देशान् उद्दिश्य प्रवासं करोति। तत्र सर्वत्रापि अभ्यागत आचार्यस्य रूपेण कार्यम् अकरोत्। नाम सर्वत्रापि संस्कृतं पाठितवान्। मासे द्विवारं त्रिवारं गच्छति स्म, सप्ताहे एकवारं द्विवारं गच्छति स्म। आहत्य विदेशे अपि संस्कृतस्य अध्यापनं करोति एषः महोदयः। शताधिक देशविदेशीय सम्मेलनेषु प्रबन्धमण्डनं कृतवान्, अध्यक्षस्थानं च अलङ्कृतवान्। पश्यतु, सेमिनार् इति वदामः, संस्कृतभाषायाः विचारसङ्किरणं। तत्रापि महती सभा सर्वदा आयोज्यते। तस्यां सभायाम् अध्यक्षस्थानम् अलङ्कृत्य मार्गदर्शनं कृतवान् सत्यव्रत शास्त्री महोदयः। प्रिय छात्राः, एवं अस्य जीवने कश्चन प्रसङ्गः समजनि। थाईलैंड देशस्य राजकुमारी महाचक्री सिरिन्दो महोदयां संस्कृतं पाठितवान् एषः महोदयः। नाम सा राजकुमारी इच्छति स्म संस्कृतस्य अध्ययनार्थं मां संस्कृतं पाठयतु इति निवेदितवती। तदनुगुणम् एषः महोदयः तां संस्कृतं पाठितवान्। एकदा शास्त्री महोदयः बैंकाक् नगरे विद्यमानस्य ग्रन्थालयं गच्छति। तत्र ग्रन्थालयस्य प्रमुखः आसीत् शूफक् महाशयः। अत्र संस्कृतग्रन्थाः न सन्ति, भवता संस्कृतग्रन्थः विरच्यते चेत् महदुपकाराय भवति इति वदति। तदनुगुणम् एषः महोदयः तस्य निवेदनानुगुणं संस्कृतग्रन्थस्य रचनां करोति। विषयः कः? अनेन विरचितस्य ग्रन्थस्य विषयः कः इत्युक्ते, पश्यन्तु, थाई देशस्य सौन्दर्यं, संस्कृतिं, नागरिकाणां जीवनशैलीं, राजपरिवारस्य संस्कृतभाषाप्रीतिम् उद्दिश्य एषः ग्रन्थं रचयति। थाई देशविलासम् इति तस्य ग्रन्थस्य नाम। थाई देशस्य विलासं। पश्यतु, एतत् खण्डकाव्यं। यथा कालिदासकविना मेघदूत मेघसन्देश इति कथ्यते, तादृश खण्डकाव्यं विरचितम्। एवमेव अनेन महोदयेन थाई देशविलासम् इति खण्डकाव्यं रचितं। प्रिय छात्राः, एवमेव महाकाव्यमपि एतेन महोदयेन विरचितमस्ति, श्रीरामकीर्ति महाकाव्यम् इति। एतत्तु महाकाव्यमस्ति, संस्कृतभाषया अनूद्य कृतमस्ति। वस्तुतः मूलग्रन्थः थाई देशस्य भाषाया विराजते। तया भाषया संस्कृतभाषायाम् एनं ग्रन्थं रचितवान् एषः महोदयः। अग्रे पश्यामः। पश्यतु, राजकुमारी महाचक्री सिरिन्दो अपि काव्यं श्रुत्वा सन्तुष्टा भूत्वा काव्यं थाई भाषया अनूदितवती। महोदयस्य भाषाशैलीं दृष्ट्वा, विद्वत् लोकं दृष्ट्वा सा राजकुमारी प्रभाविता जाता। अपि च पुनः थाई भाषया अनुवादं कृतवती। पश्यन्तु प्रिय छात्राः, अग्रिमभागः अन्यस्मिन् अवधौ पाठ्यते। इदानीं व्याकरणांशाः एवं भवन्ति। व्याकरणं विना भाषायाः ज्ञानं न भवति। यदि भाषायाः ज्ञानम् आवश्यकं, व्याकरणम् अनिवार्यम्। अतः लिङ्गविभक्तिवचन, सन्धिविभागः, समासः, कारकम् एवं लकारपुरुषवचनानि, एते सर्वेपि विचाराः अत्र प्रस्तूयन्ते। भाषया इति अस्ति, स्त्रीलिङ्गः, तृतीया विभक्ति एकवचनं। कृत्वा इति अस्ति, भवन्तः जानन्ति, पठित्वा, लिखित्वा, पीत्वा, दत्त्वा, एतानि सर्वाणि उदाहरणानि भवन्ति। त्वान्त अव्ययं, कृदन्त अव्ययम्। अत्र अधीतवान् इति अस्ति, पठितवान्, कृतवान्, गतवान्, एतानि सर्वाणि भूतकृदन्तानि भवन्तः पठितवन्तः। सावधानेन
प्रथमपुरुषस्य एकवचनरूपम्। आसीत् इति अस्ति लङ्लकारस्य प्रथमपुरुषस्य एकवचनं रूपम्। लिखतु लोट्लकारः इत्याह यण् सन्धिः। वयं जानीमः दशलकाराः सन्ति। लङ्लकारस्य रूपं ज्ञातुं कश्चन उपायः गुरुभिः कक्ष्यायां पाठ्यते। यत्र क्रियापदात् पूर्वम् अ इति वर्णः श्रूयते तत् क्रियापदं लङ्लकारस्य। एवमेव क्रियापदस्य अन्ते तु इति वर्णः यदि श्रूयते तत् क्रियापदं लोट्लकारस्य। एवं प्रथमं सोपानम्। अग्रे विवरणं प्राप्तव्यमेव। सामान्यतः ज्ञातुम् एते विचाराः आरम्भस्तरे पाठ्यन्ते। एवं इति प्लस् आह इत्याह यण् सन्धिः। सन्धौ प्रकारत्रयम् अस्ति, यथा स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धिः। अत्र स्वरसन्धौ यण् सन्धिः अन्तर्भवति। पश्यन्तु छात्राः, वाक्यरचना कौशलं सम्पादनीयं। क्रियाकलापः प्रदत्तः। वाक्यरचना कौशलं तर्हि कथं ज्ञातव्यमस्ति? एषः उपक्रमः कथं ज्ञातव्यः? डॉक्टर सत्यव्रत शास्त्री महोदयः बृहत्तरभारतम् इति ग्रन्थं लिखितवान्। डॉक्टर सत्यव्रत शास्त्री महोदयः पत्रकाव्यम् इति ग्रन्थं लिखितवान्। अलिखत्, अरचयत्, रचितवान् एवम् उपयोक्तुं शक्नुमः। एवमेव डॉक्टर सत्यव्रत शास्त्री महोदयः बोधसत्वचरितम् इति महाकाव्यं विरचितवान्, लिखितवान्। डॉक्टर सत्यव्रत शास्त्री महोदयः श्री गुरुगोविन्दचरितम् इति खण्डकाव्यं रचितवान्। एवं बहून् ग्रन्थान् विरचय्य संस्कृतभाषालोके स्वयोगदानं दत्तवान् अस्ति डॉक्टर सत्यव्रत शास्त्री महोदयः। लिखन्तु प्रियछात्राः, सर्वदा वाक्यरचना कौशलं सम्पादनीयं भवति। अविनाशः शालां गतवान्, राधा पुस्तकं पठितवती, अथवा पिता कार्यालयम् अगच्छत्। एवं लघुवाक्यद्वारा भाषायाः ज्ञानं सम्पादनीयम्। इदानीम् अन्यः उपक्रमः संयोजयत। एवमस्ति, जननी माता इति समानार्थकपदम्, अपत्यम् इत्यस्य तनयः, द्वितीया इत्यस्य पत्नी इति समानार्थकपदम्। प्रियछात्राः, द्वितीया इत्युक्ते विभक्तेः नाम अपि अस्ति। अत्र तु पत्नी इति पर्यायपदं, समानार्थकपदम्। द्वितीया सहधर्मिणी इति अमरकोशः। जाया इत्यपि नाम। एवं समानार्थकपदानि ज्ञातव्यानि। एवमेव सूक्तोत्तरं चित्वा लिखत। MCQ इति वदामः खलु। एवं तत्र प्रश्नाः भवन्ति। चयनार्थं 4 उत्तराणि प्रदीयन्ते। साधु उत्तरं किम् अस्ति इति सम्यक् परिशील्य उत्तरं लेखनीयम्। राजकुमारः अस्य स्त्रीलिङ्गरूपम् एवं भवति। राजकुमारी, राजकुमारा, राज्ञी, राजा। किं साधु उत्तरं जानन्ति खलु भवन्तः? पश्यन्तु, राजकुमारी। किम् उत्तरं साधु अत्र? राजकुमारी, स्त्रीलिङ्गरूपम्। एवं प्रियछात्राः, अपाठयत्, अत्र एषः लकारः अस्ति इति वदामः। लट्लकारः, लिट्लकारः, लोट्लकारः, लङ्लकारः। अपाठयत् इत्यत्र अ इति वर्णः अस्ति। अतः कः लकारः भवितुमर्हति? चिन्तयन्तु सावधानेन। चिन्तयन्तु प्रियछात्राः। समीचीनं, सर्वे ज्ञातवन्तः इति भावयामि। अपाठयत्
पश्यतु लङ् लकारः अपाठयत् अवदत् अलिखत् अपश्यत् इत्यादि वदामः खलु लङ् लकारस्य रूपम्। एवम् अन्यः प्रश्नः गवेषणम् अस्य समानार्थकपदम् इदं भवति अनुग्रहम् अनुमतिः अन्वेषणम् आशीर्वादः। किं साधु उत्तरमस्ति पश्यामः। पश्यन्तु प्रियछात्राः, गवेषणं नाम अन्वेषणं रिसर्च् संशोधनम् इत्यर्थः। इदानीं गृहकार्यं प्रदीयते, छात्राः सावधानेन लिखन्तु। अत्रापि क्रियाकलापः प्रदत्तः। प्रथम प्रधानप्रश्नः अस्ति एकवाक्येन उत्तरं लिखत। प्रथमः प्रश्नः संस्कृतसाहित्यक्षेत्रे ज्ञानपीठप्रशस्तिपुरस्कृतः कः? पश्यन्तु उत्तरम् एवमस्ति संस्कृतसाहित्यक्षेत्रे ज्ञानपीठप्रशस्तिपुरस्कृतः डॉक्टर सत्यव्रत शास्त्री महोदयः। पश्यन्तु द्वितीयः प्रश्नः सत्यव्रत शास्त्री महोदयः कदा कुत्र अजायत? सत्यव्रत शास्त्री महोदयः क्रिस्तशक 303 वर्षे सेप्टेम्बर् मासस्य 19 दिनाङ्के लाहोर् नगरे अजायत। ज्ञातम्? इदानीं तृतीयः प्रश्नः बाल्ये शास्त्री महोदयस्य गृहपरिसरः कथम् आसीत्? पुनः पठामि। बाल्ये शास्त्री महोदयस्य गृहपरिसरः कथम् आसीत्? बाल्ये शास्त्री महोदयस्य गृहपरिसरः संस्कृतमयः आसीत्। सर्वे संस्कृतभाषया सम्भाषणं कुर्वन्ति स्म, संस्कृतभाषा शिक्षणं प्राप्तवन्तः, अतः गृहपरिसरः संस्कृतमयः आसीत्। शास्त्री महोदयः एमए पदवीं कुत्र प्राप्तवान्? जानन्ति भवन्तः, पंजाब विश्वविद्यालये प्राप्तवान्। रिक्तस्थानं पूरयत। बालक सत्यव्रतस्य हृदये डैश प्रीतिरजायत। कस्मिन् विषये प्रीतिः अजायत? द्वितीयः प्रश्नः साहित्यक्षेत्रे सर्वश्रेष्ठ प्रशस्तिः डैश अस्ति। तृतीयः प्रश्नः संस्कृतं नाम इति डैश इति महाकविः दण्डी उक्तवान्। संस्कृतं नाम डैश इति महाकविः दण्डी उक्तवान्। उत्तराणि चिन्तयन्तु, कानि उत्तराणि भवितुमर्हन्ति। प्रियछात्राः पश्यतु, प्रथमप्रश्नस्य उत्तरं संस्कृतभाषायां प्रीतिरजायत। एवमेव ज्ञानपीठप्रशस्तिः श्रेष्ठप्रशस्तिः अस्ति। एवं संस्कृतं नाम दैवी वाक् इति दण्डिना कथितम्। इदानीम् अन्यः कश्चन क्रियाकलापः। अविभागे महाचक्री शिरीन्दो, ज्ञानपीठप्रशस्तिः उषा सिल्फ्कोर्न् इति अस्ति। द्वितीयभागे नाम आ इत्यस्मिन् भागे राजकुमारी सर्वश्रेष्ठप्रशस्तिः पत्नी विश्वविद्यालयः। एवम् उत्तराणि प्रदत्तानि। अर्थः अभवत्, अवगतं वा? प्रियछात्राः कृपया लिखन्तु, सावधानेन लिखन्तु। महाचक्री शिरीन्दो राजकुमारी एवं क्रमेण उत्तराणि सन्ति। पश्यन्तु, समीचीनम्। दशभिः वाक्यैः उत्तरं संस्कृतभाषया, कन्नडभाषया, आङ्ग्लभाषया वा लिखत। एवं शास्त्री महोदयस्य बाल्यजीवनं विवृणुत। एवं गृहकारस्य उत्तराणि लिखन्तु गृहे उपविश्य। यदा शालायाः आरम्भः भवति, गुरवः मिलन्ति, गुरूणां सन्निधौ एतत् प्रदर्शनीयं भवति। सर्वेषां प्रश्नानाम् उत्तराणि लिखन्तु गृहे उपविश्य इति उक्त्वा पुनः धन्यवादाः, शुभं भूयात्। अत्रैव बेङ्गलूरु महानगरस्थ पीण्या मध्ये सर्वकारीयप्रौढशाला गवर्नमेंट हाईस्कूल मध्ये
संस्कृत अध्यापकः मम नाम नारायण भट्ट इति नमामि वदतु संस्कृतं जयतु भारतं शुभं भूयात् धन्यवादः।